ईश्वरः परमकृष्ण सच्चिदानंद विग्रह अनादिरादिर्गोविन्दः सर्वकारणकारणम् चिन्तामणि प्रकरसत्मसुकल्पवृक्ष लक्षावृतेषु सुरभिरभिपालयन्तम् लक्ष्मी सहस्र शतसंभ्रम सेव्यमानं गोविन्दम् आदिपुरुषं तमहं भजामि। वेणुं कनन्तं अरविन्ददलायताक्षं बर्हावतं समसितं बुधसुन्दराङ्गम् कन्दर्पकोटिकमनीय विशेषशोभं गोविन्दम् आदिपुरुषं तमहं भजामि। आलोलचन्द्रकलसद् वनमाल्यवंशी रत्नांगदं प्रणयकेली कलाविलासम् श्यामं त्रिभंगललितं नियतप्रकाशं गोविन्दम् आदिपुरुषं तमहं भजामि। अंगानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मय सदुज्जल विग्रहस्य गोविन्दम् आदिपुरुषं तमहं भजामि। अद्वैतमच्युतम् अनादिम् अनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभम् अदुर्लभमात्मभक्तो गोविन्दम् आदिपुरुषं तमहं भजामि। पन्थास्तु कोटिशतवत्सरसंप्रगम्य वायोरथापि मनसो मुनिपुङ्गवाना सोपस्ति यत्प्रपदसिं न विचिन्ततत्ते गोविन्दम् आदिपुरुषं तमहं भजामि। एकोपसौ रचयितुं जगदण्डकोटिं यच्छक्तिरस्ति जगदण्डचयाजदन्त अण्डान्तरस्थ परमाणुचयान्तरस्थम् गोविन्दम् आदिपुरुषं तमहं भजामि। यद्भावभावितो धियो मनुजस्तथैव संप्राप्य रूपमहिमा शनजानभूषा सूक्तैर्जमेव निगमप्रथितैस्तुवन्ति गोविन्दम् आदिपुरुषं तमहं भजामि। आनन्दचिन्मय रस
प्रतिभाविताभिस्ताभिर्जयेव निजरूपतया कलाकी गोलोको एव निवसत्यखिलात्मभूतो गोविन्दम् आदिपुरुषं तमहं भजामि। प्रेमाञ्जनच्छुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरम् अचिन्त्यगुणस्वरूपं गोविन्दम् आदिपुरुषं तमहं भजामि। रामादिमूर्तिषु कला नियमेन तिष्ठन् नानावतारमकरोद् भुवनेषु किन्तु कृष्ण स्वयं समभवत् परमपुमांजो गोविन्दम् आदिपुरुषं तमहं भजामि। यस्य प्रभा प्रभवतो जगदण्डकोटि कोटिशेष वसुधादि विभूतिभिन्नम् तद्ब्रह्मा निष्कलम् अनन्तमशेषभूतम् गोविन्दम् आदिपुरुषं तमहं भजामि। माया हि यस्य जगदण्ड शतानि सूते त्रैगुण्य तद्विषयवेद वितायमान सत्यावलम्बी परसत्त्वविशुद्धसत्त्वं गोविन्दम् आदिपुरुषं तमहं भजामि। आनन्दचिन्मयरसात्मतया मनोषु यः प्राणिनां प्रतिफलं स्मरतामुपेत्य लीलायितेन भुवनानि जयत्यजस्रं गोविन्दम् आदिपुरुषं तमहं भजामि। गोलोकनाम्नि निजधाम्नि तले च तस्य देवी महेश हरिधामसु तेषु तेषु ते ते प्रभावनिचया विहिताश्च येन गोविन्दम् आदिपुरुषं तमहं भजामि। सृष्टिस्थितिप्रलयसाधनशक्तिरेका छायेव यस्य भुवनानि बिभर्ति दुर्गा इच्छानुरूपम् अपि यस्य च चेष्टते सा गोविन्दम् आदिपुरुषं तमहं भजामि। क्षीरं यथा दधि विकारविशेषयोगात्
संजायते नहि ततः पृथगस्ति हेतो सम्भुतामपि तथा समुपैति कार्यात् गोविन्दम् आदिपुरुषं तमहं भजामि। दीपार्चिरे बहि दशान्तरमभ्युपेत्य दीपायते विवृतहेतु समानधर्मा जस्तादृगे वहि विष्णुतया विभाति गोविन्दम् आदिपुरुषं तमहं भजामि। जाकारणर्नवजले भजति स्म जोग निद्रामनन्त जगदण्डसरोमकूप आधारशक्तिमवलम्ब्य परां स्वमूर्तिं गोविन्दम् आदिपुरुषं तमहं भजामि। जस्यैकनिश्शसितकालमथावलम्ब जीवन्ति लोमविलजा जगदण्डनाथा विष्णुर्महान् सैहजस्य कलाविशेष गोविन्दम् आदिपुरुषं तमहं भजामि। भास्वान् यथास्म सकलेषु तेज निजेषु स्वीयं कियत् प्रकटयत्तपि यद्वदत्र ब्रह्मा जयेश जगदण्डविधानकर्ता गोविन्दम् आदिपुरुषं तमहं भजामि। यत्पादपल्लवयुगं विनिधाय कुम्भ द्वन्द्वे प्रणाम समये सगनाधिराज विघ्नान् विहन्तुम् अलमस्य जगत्त्रयस्य गोविन्दम् आदिपुरुषं तमहं भजामि। अग्निर्मही गगनमम्बुमरुद्विषश्च कालस्तथात्ममनसीति यगत्रयानि यस्माद्भवन्ति विभवन्ति विशन्ति यञ्च गोविन्दम् आदिपुरुषं तमहं भजामि। यच्चक्षुरेष सविता सकलग्रहाणां राजा समस्तसुरमूर्ति अशेषतेजा यस्याज्ञया भ्रमति संभृतो कालो चक्रो गोविन्दम् आदिपुरुषं तमहं श्रुतयस्तपांसि ब्रह्मादि गीतपतदाभयश्च यद्दत्यमात्र विभव प्रकट प्रभा गोविन्दम्
आदिपुरुषं तमहं भजामि। जस्तीन्द्रगोपमथवेन्द्र महस्सकर्मो बन्धानुरूपफलभाजनमातनोति कर्माणि निर्दहति किन्तु च भक्तिभाजा गोविन्दम् आदिपुरुषं तमहं भजामि। जं क्रोधकाम सहज प्रणयादिभीति वात्सल्य मोह गुरुगौरवसेव्य भावै संचिन्ता तस्य सदृशिं तनुमापुरेते गोविन्दम् आदिपुरुषं तमहं भजामि। श्रियकान्ता कान्ता परमपुरुष कल्पतरो द्रुमा भूमिश्चिन्तामणि गानमयि तोयममृतम् कथागानं नाट्यं गमनमपि वंशीप्रियसखी चिदानन्द ज्योति परमपि तदसादम् अपि च सजत्र क्षीराब्धि श्रवति सुरभिभश्च सुमहा निमेषार्धाखो वा व्रजति नहि यत्रापि समय भजे श्वेताद्वीपं तमहमिह गोलकम् इति जं विदन्तस्तु सन्त क्षितिविरलचरा कतिपये